హలో श्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ओजसे जुहोमि योजो विदो ओजो विदसि ओजो विदित्योजः विदो अस्योजः ओजो मामासि आसीन्मा अहमोजः हासिषं मामोजः आसीत् सूर्यभ्राजस्विन् भ्राजस्वी त्वं देवेषु भूया भ्राजस्वन्तं मायुष्मन्तं वर्चस्वन्तं मनुष्येषु गुरुवायोश्च राजसे जुहोमि सुवर्विदसि सुवः आसीन्मा अहगुं सुवः हासिषं मागुं सुवः आसीन्मयि मेधां मयि प्रजां मयि प्रजामिति प्राजा मय्यग्निः तेजो दधातु मयि मेधां मयि प्रजामिति प्राजा इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि प्रजामिति प्राजा मयि सूर्यो भ्राजो दधातु वायुर्हिं कर्ता कर्ताग्निः कर्तेतिहिं कर्ता प्रस्तोता प्रजापतिः प्रजापतिः साम बृहस्पतिरुद्गाता विश्वे विश्वे देवाः उपगातारो मरुतः मरुतः प्रतिहर्तारः प्रतिहर्तार इति प्रतिहर्तारः निधनन्ते ते देवाः प्राणभृतः प्राणभृत इति प्राणभृतः प्राणं मयि मयि दधतु एतद्वै सर्वमद्भर्युः उपाकुर्वन्नुत्कातृभ्यः कातृभ्य उपाकरोति उपाकरोति ते आकरोति
देवाः प्राणभृतः प्राणभृतः प्राणम् प्राणभृत इति प्राणभृतः प्राणम् मयि प्राणमिति मयि दधतु इत्याह एतदेव सर्वमात्मन् धत्ते धत्त इडा देवहोर्मनुः देवहोरिति देवाहो मनुर्यज्ञनीः बृहस्पतिः यज्ञनीरिति यज्ञानी बृहस्पतिरुक्थामदानि मदानि शगुंसिषद् मदानीत्युक्थामदानि शगुंसिषद् विश्वे देवासूक्तवाचः पृथिवी सूक्तवाच इति सूक्ता वाचः मातः मधु मधुमनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमती देवेभ्यः मधुमती देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तम् देवाः अवन्तु शोभायै पितरः नो मदन्तु मदन्तु प्राहन्तु गायत्रेण छन्दसा प्रियं पाठः उपावेहि रुद्रास्वा प्रारहन्तु त्रैष्टुभेन छन्दसा छन्दसेन्द्रस्य प्रियं पाठः उपावेहि यास्त्वा प्रारहन्तु जागतेन छन्दसा विश्वेशान् देवानां प्रियं पाठः उपावेहि मान्दासु ते शुक्रमाधो नोमि भन्दनासु कोतनासु नूतनासु रेषीषु मेषीषु वासीषु विश्वभृत्सु माध्वीषु विश्वभृत्स्विति विश्वभृत्सु माध्वीषु ककुहासु शक्वरीषु शुक्रासु ते शुक्रमाधो नोमि शुक्रन्दे शुक्रेण गृह्णामि रूपेण सूर्यस्य रश्मिभिः अस्मिन् उग्रा अचुच्यवुर्दिवः धारा असश्चता भगो रूपं वृषभस्य रोचते बृहद् सोमस्य पुरोगा शुक्रः इति पुरः शुक्रस्य पुरोगा इति पुरः गाः जागृभितस्मै ते सोमाय स्वाहा होषित्वं वन्देवा सोमगायत्रेण छन्दसाग्रे प्रियं पाठो अपि वशीत्वं वन्देवा सोमत्रैष्टुभेन छन्दसेन्द्रस्य प्रियं पाठः अपि अस्मत्सखा
सखात्वम् अस्मत्सखेत्यस्मत् सखा देवा देव सोमा सोमजागतेन जागतेन छन्दसा विश्वेशान् देवानाम् प्रियम् प्रियम् पाथः अभिः प्राणः प्राण एतो प्राण इति प्राणः परावतः इति परावतः अन्तरिक्षात् दिवः दिवस्परि आयुः पृथिव्याः अमृतमसि प्राणाय त्वा प्राणायेति प्राणायेति त्वा राज्ञी मे राज्ञी इति इन्द्र अग्नि वर्चः कृणुताम् वर्चः सोमः सोमो बृहस्पतिरिति बृहस्पतिः वर्चो मे विश्वे देवाः वर्चः वर्चो मे धत्तम् अश्विनेत्यश्विना धन्वेवा यत् यदि मनोवोचत् ब्रह्माणि तदिति तत् विश्वानि काव्यानेमिश्चक्रमिव भवत् एतद्वै नामधेयम् गुह्यम् नामधेयमिति नामधेयम् गुह्यम् यत् मान्दासु धावा इत्याधावा मान्दासु ते शुक्रमाधूनोमि नामधेयेन गुह्येनेति नामधेयेन दिवः वृष्टिमवावरुन्धे शुक्रन्ते शुक्रेण गृह्णामीति तद्वै रूपं यद् रात्रिः सूर्यस्य रश्मयः रश्मयो वृष्ट्याः ईशतेऽह्नः एव रूपेण सूर्यस्य रश्मिभिः रश्मिभिः वृष्टिम् श्यावयति अनुच्यवुरिति यथा यजुरेव यजुरिति यथा यजो ककुहगं रूपं वृषभस्य रोचते बृहत् ककुहगं रूपं यत् वृष्टिः रूपेणैव वृष्टिमवारुन्धे यत् सोमादाभ्यन्नाम हविर्यजति योदाभ्यं गृहीत्वा सोमाय जुहोति परा वै एतस्यायुः आयुः प्राणः प्राण इति प्राणः अगुंशं गृह्णाति प्राणः प्राण इति प्राणः परावतः इति परावतः आयुरेव प्राणम् प्राणमा
आत्मन् प्राणमिति प्राणम् आत्मन् धत्ते मृतम् अमृतमसि प्राणाय प्राणाय त्वा प्राणायेति प्राणायामेति हिरण्यम् हिरण्यमभिवीयनिति अनित्यमृतम् अमृतं वै हिरण्यम् हिरण्यमायुः आयुः प्राणः प्राणो मृतेन प्राण इति प्राणः अमृतेनैव देवायुः आयुरात्मन् आत्मन् धत्ते शतमानं भवति शतमानमिति शतमानं भवति शतायुः शतायुः पुरुषः शतायुरिति शता आयुः पुरुषस्यतेन्द्रियः शतेन्द्रिय आयुषी शतेन्द्रिय इति शता इन्द्रियः आयुष्येव देवेन्द्रिये प्रतिष्ठति सत्यपः उपस्पृशति भेषजं वै आपः आपो भेषजमेव एव कुरुते इति कुरुते वायुरसि प्राणः प्राणो नाम प्राण इति प्राणः नाम सवितुराधिपत्ये आधिपत्ये पानम् आधिपत्य इत्याधिपत्ये पानम् मे पानमित्यपानं मेधाश्चक्षुः चक्षुरसि श्रोत्रं श्रोत्रम् नाम धातुः धातुराधिपत्ये आधिपत्य आयुः आधिपत्य इत्याधिपत्ये आयुर्मे वेदाः रूपमसि वर्णः वर्णो नाम बृहस्पते बृहस्पतेराधिपत्ये आधिपत्ये आधिपत्य इत्याधिपत्ये यामिति प्राजारतम् नमसि असि सत्यम् सत्यं नाम रामेन्द्रस्याधिपत्ये आधिपत्ये क्षत्रम् आधिपत्य इत्याधिपत्ये क्षत्रम् मे भूतम् भूतम् भूतमसि असि भव्यम् भव्यं नाम पितॄणामाधिपत्ये आधिपत्ये पाधिपत्य आधिपत्य इत्याधिपत्ये अपामोषधीनां गर्भं धारस्य व्योमने व्योमनऋतस्य व्योमन इति ओमने ऋतस्य विभोमने विभोमनऋतस्य विभोमन इति विभोमने ऋतस्य विधर्मणे धर्मणऋतस्य धर्मण इति विधर्मणे ऋतस्य सत्याय सत्यायर्तस्य ज्योतिषे ज्योतिषे प्रजापतिः प्रजापतिर्विराजम् प्रजापतिरिति प्रजापतिः विराजमपश्यत् विराजमिति विराजम् अपश्यत्तया भूतम् भूतम् च भव्यम् भव्यम् च सृजता ऋषिभ्यः स्थिरः ऋषिभ्यः जमदग्निः जमदग्निस्तपसा पश्यत् पश्यत्तया वै सः प्रश्नीन् कामान् सृजता तत् प्रश्नीनां प्रश्नित्वं यत् प्रश्नित्वमिति प्रश्नित्वं यत् प्रश्नयः गृह्यन्ते प्रश्नीनेव देवतैः कामान् यजमानः यजमानो वा अवरुन्धे वायुः वायुरसि प्राणः प्राणो नाम प्राण इति प्राणः प्राणापानौ प्राणापानमेव प्राणापानाविधि प्राण अपानौ एव अवरुन्धे चक्षुरसि श्रोत्रं श्रोत्रन्नाम आयुरेव अवरुन्धे रूपमसि वर्णः नाम प्रजा
प्राजा देवावरुन्धे सरुतं नमसि सत्यं सत्यनामेति क्षत्रं क्षत्रमेव देवावरुन्धे भूतं भूतमसि भव्यं भव्यन्नामेति वसवः वै ओषधीनां गर्भः पशूनेवावरुन्धे एतावद्वै पुरुषं परितः परितस्तत् देवावरुन्धे भरतस्य योमने योमन इति वि ओमने इयं वै भरतस्य व्योमा योमेति वि ओमा अभिजयति जयत्युर्दस्य विभूमने भूमन इति वि भूमने अन्तरिक्षं वै भारतस्य विभूमान्तरिक्षं विभूमेति विभूमा अन्तरिक्षमेव अभिजयति विधर्मणे धर्मण इति विधर्मणे योर्वै तस्य विधर्मा धर्मदिवं विधर्मेति विधर्मा दिवमेव अभिजयति जयत्युर्दस्य सत्यायेति दिशः तस्य सत्यं दिशः अभिजयति जयत्युर्दस्य ज्योतिषे ज्योतिष इति सुवर्गः वै सुवर्ग इति सुवहागः लोकः लोकऋतस्य ज्योतिः सुवर्गमेव सुवर्गमिति सुवहागम् एव लोकमभिजयति जयत्येतावन्तः एतावन्तो वै देवलोकाः देवलोका इति देवालोकाः अभिजयति सम्पद्यन्ते दशाक्षरा विराटक्षरेति दश अक्षरा विराडिति विराट् विराजी विराडिति विराज्येव विराजीति विराजी अन्नाद्ये प्रति अन्नाद्य इत्यन्न अद्ये तिष्ठति तिष्ठति यज्ञेन अरुन्धतेत्यवा अरुन्धता परत्वमिति परत्वं यत्परे दृश्यन्ते यद् देवा यज्ञेन अवरुन्धे तस्य अवरुन्ध इत्यवरुन्धे तस्यावरुध्ये अवरुद्धा इत्यवरुध्ये प्रथमं गृह्णाति इममेव तेन लोकमभिजयति द्वितीयमन्तरिक्षं तेन यं तृतीयममुमेव तेन लोकमभिजयति यते दृश्यन्ते एषा लोकानामभिजित्या उत्तरेषु अभिजित्या इत्यभिजित्ये उत्तरेष्वः उत्तरेष्विद्युदुत्तरेषु स्वमुतः अस्विर्यः अमुतोर्वाञ्चः
सर्वाञ्चो गृह्यन्ते अभिजित्येत्यभिजित्या देवेमानान् लोकान् पुनः इमं लोकं प्रत्यवरोहन्ति प्रत्यवरोहन्तीति प्रति अवरोहन्ति पूर्वेष्वः सुहस्वितः स्वित्यः इतः पराञ्चः गृह्यन्ते तस्मात् तस्मादितः इतः पराञ्चः इमे लोकाः उत्तरेषु उत्तरेष्वहस्वोत्तरेष्विद्युतरेषु स्वमुतः स्वित्यः सोऽमुतोर्वाञ्चो गृह्यन्ते तस्मादमुतः तोर्वाञ्च इमे लोकास्तस्मात् यातयाम्नो लोकायातयाम्न इत्ययातयाम्नः लोकान् मनुष्या उपजीवन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यादभ्यः ओषधयः इत्यद्भ्यः ओषधयः सम्भवन्ति ओषधयः ओषधयो मनुष्याणामन्नं प्रजापतिमिति प्रजापतिं प्रजा अनु प्रजा इति प्रजायन्ते जायन्त इति परान् अन्विति ब्रूयाद्यद् गृह्णात्यद्भ्यः ओषधीभ्यो गृह्णामि ओषधीभ्य इत्योषधीभ्यः गृह्णामीति तस्मादभ्यः ओषधयः इत्यद्भ्यः ओषधयः सम्भवन्ति यत् गृह्णाति गृह्णात्योषधीभ्यः ओषधीभ्यस्त्वाषधीभ्य इत्योषधीभ्यः प्रजाभ्यो गृह्णामि प्रजाभ्यः गृह्णामीति तस्मादोषधयः ओषधयो मनुष्याणामन्नम् गृह्णाति प्रजाभ्यः इति प्रजाभ्यः प्रजापतये गृह्णामि प्रजापतय इति प्रजापतये गृह्णामीति तस्मात् प्रजापतिमिति प्रजा अनु प्रजा इति प्रजायन्ते जायन्ते प्रजापतिर्देवासुरान् प्रजापतिरिति प्रजापतिः देवासुरान् सृजत देवासुरानिति देवा असुरा असृजत तत् अनुयज्ञः सृज्यत यज्ञम् यज्ञम् छन्दागुंसि छन्दागुंसिते विश्वञ्चो अक्रामन् सः असुराननो यज्ञम् छन्दागुंसिते देवा अमन्यन्तामि वै इदमभूवन् यद्वयग्स्मः इति प्रजापतिमुपाधावन् सः ब्रवीत् प्रजापतिः प्रजापतिश्छन्दसा प्रजापतिरिति प्रजापतिः
पतिः छन्दसां वीर्यं वीर्यमादाय आदाय तत् आदायेत्यादाय तद्वः दास्यामीति सः छन्दसां वीर्यं वीर्यमादाय आदाय तत् आदायेत्यादाय तेभ्यः प्रायच्छत् अनुच्छन्दागोऽसि आक्रामन् छन्दागुंसि यज्ञः यज्ञस्ततः देवा अभवन् परासुराः एवं छन्दसां वीर्यं वेदाश्रावयास्तु श्रौषड्यजामहे वषट्कारः षट्कारो भवति षट्कार इति वषट्कारः भवत्यात्मना आत्मना परास्य भ्रातृव्यः भ्रातृव्यो भवति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मै कमद्भर्युः श्रावयतीति छन्दसां वीर्यायेति ब्रूयादेतद्वै छन्दसां वीर्यमाश्रावयास्तु श्रौषड्यजामहे वषट्कारः षट्कारो यः षट्कार इति वषट्कारः एवं वेदसवीर्यैरेव वीर्यैः छन्दोभिरर्चति छन्दोभिरिति छन्दः अर्चति यत् किञ्चार्चति यत् इन्द्रः इन्द्रो भृत्रमहन्नमेध्यं तत् अपावपदित्यपावपदमेध्यं तत् कस्मादैन्द्रः इन्द्रो यज्ञः स्थातोरिति संस्थातोरिन्द्रस्य वै एषा यज्ञिया तनोर्यद् यज्ञः यज्ञस्तामेव तद्यजन्ति एवं वेदोपायनं यज्ञः नमति आयुर्दा आयुर्दा इत्यायुः हविषः षाणो घृतप्रतीकः प्रतीको घृतयोनिः घृतप्रतीक इति घृता प्रतीकः हृदयोनिरिति घृता योनिः घृतं पीत्वा मधु चारुगव्यं पिता पुत्रमभिरक्षतादिममिमम् आवृष्यते वै एतद्यजमानः यजमानो यदेनयोः श्रुतं कृत्येति श्रुतं अग्ने
प्रत्यायुः दाहे हविषः जुषाणः जुषाण इति अवभृतमभैष्यन् अवैष्यन् जुहुयात् वैष्यन्नित्यवा एष्यन् जुहुयादाहुत्यैवाहुत्येत्याहुत्या येनौषमयति आर्तिम् आर्तिमार्च्छति यजमानः यजमानो यद् कुसीदमप्रदीप्तम् अप्रदीप्तम् मयि अप्रदीप्तमित्यप्रदीप्तम् मयि येन यमस्य बलिना चरामीति चरामि इहैव एव सन्निरवदये तत् निरवदयैः अवदये अग्ने अनृणः भवामीति भवामि विश्वलोपविश्वधावस्य विश्वलोपेति विश्वलोपावस्य विश्वदावस्येति विश्वदावस्य आसञ्जुहोमि यग्धादेकः आदित्यग्धा अतो एको हुतादेकः हुतादित्यहुत एकः समसनादेकः समसनादिति समसना अतो एक इत्येकः येनः कृण्वन्तु भेषज भेषजगुंसदः सह वरेण्यमिति वरेण्यम् अयन्नः नभसा पुरः स्फानः स्फानो स्फान इति संस्फानः अभिरक्षतु रक्षत्विति रक्षतु समर्त्यै बहवः समर्त्या इत्यसंहृत्यै बहवो नः गृहाः असन्नित्यसन्नः वनस्पते ऊर्जन्नः देहि भद्रया भद्रयेति भद्रया नष्टमाकृधि पुनः कृधि एव सहस्रपोषस्य स्थानेति सहस्रपोषस्येशिषे सहस्रपोषस्येति सहस्रपोषस्य शिषे सह स्वाज्यानि गोरायः रायस्पोषम् पोषगो सुवीर्यम् सुवीर्यगुम् संवत्सरेणा वीर्यमिति सोवीर्यम् संवत्सरेणा स्वस्तिम् संवत्सरेणामिति संवत्सरेण स्वस्तिमिति स्वस्तिम् अन्यर्पावयमः यमी कुसीदम् वै एतद्यमस्य यजमानः दत्ते यत् ओषधीभिर्वेदिम् ओषधीभिरित्योषधीभिः विगृणाति यत् अनुपौष्य प्रयायाग्रीवबद्धम् प्रयायादिति प्रायायाग्रीवबद्धमेन ग्रीवबद्धमिति ग्रीवबद्धम् येन ममुष्मिन् क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुंशदभिषग्वसिष्ठः देवेभ्यः कृणुतो दीर्घमायुः शतगो सहस्राभेषजानि धत्तः यज्ञन्धो राजा वरुण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः नक्षत्रगुंशदभिषग्जुषाणम् दीर्घमायुः प्रतिरद्भेषजानि कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
नमो वेङ्कटेशाय नमो वेङ्कटेशाय नमो वेङ्कटेशाय नमो